श्रीदेव्यथर्वशीर्षम्। ॐ सर्वे वै देवा देवीमुपतस्थु काशीत्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत्शून्यं च शून्यं च अहमानन्दादनानन्दो अहं विज्ञाने अहं ब्रह्मा ब्रह्माणि वेदितव्ये अहं पञ्चभूतान्ये पञ्चभूतानि अहं किलं जगत् वेदोऽहं विद्याहं विद्याहम् अजाहं नजाहम् अधश्चोर्ध्वश्च तिर्यकच्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवः अहं मित्रावरुणावुभौ बिभर्मि अहमिन्द्राग्नि अहं श्रीनावुभौ अहं सोमं त्वष्टारं पूषणं भङ्गं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत्प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मतेषु प्राव्ये यजमानाय सुन्वते अहं राष्ट्रिसङ्गमणि वसूनां चिकितुषी प्रथमा याज्ञियानाम् अहं सुवैपितर्मस्य मूर्धनमं योनिरपस्वन्तः समुद्रे य एवं वेद स देवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृते भद्राय नियताः प्रणतः अस्मतां तामाग्निवर्णा तपसा ज्वलन्ती वैरोचनीं कर्मफले सुजुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाशयित्रये ते नमः। देवी वाचं जनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रे समूर्जं दुहाना धेनुर्वागस्मानुपसुष्टुते तु कालरात्रिं ब्रह्म अस्तुतां वैष्णवीं स्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरं नमामः। पावनां शिवां महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। अदितिर्जनिष्ठदक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहाः सा मातरिश्वाभ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुश्चैसा विश्वमाता दिविद्युमः ऐसात्मशक्तिः ऐसा विश्वमोहिनी पाशाङ्कुशधनुर्वाणधरा ऐसा श्रीमहाविद्या य एवं वेद सः शोकं तरति। नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सहसाष्टो वसवः सहसेकादशः रुद्राः सहसा द्वादशादित्याः सहसा विश्वे देवाः सोमपा असोमपाश्च सहसा यातु धाना असुरा रक्षांसि पिशाचा यक्षा सिद्धाः सहसा सत्वरजस्तमांसि सहसा ब्रह्मा विष्णु रुद्ररूपिणी सहसा प्रजापतीन्द्रमानवः सहसा ग्रहणछत्र ज्योतिषी कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियदिकारसंयुक्तं विधिहोत्रसमन्वितम् अर्धेन्दुलसितं दिव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाग्माया ब्रह्मासुस्त अस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वामश्रोत्रबिन्दुसंयुक्तष्टा तृतीयकः नारायणेन सम्मिश्रो वायुश्चाधर्युक्ततः विच्चेन्नवारणकोर्णस्यान्महादानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुघां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञया यस्या अनन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका
अत एवोच्यते अज्ञेयानन्तालक्ष्या जैकान्यकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् इदमथर्वशीर्षयोधिते स पञ्चाथर्वशीर्षजपफलमाप्नोति इदमथर्वशीर्षं ज्ञात्वा योर्चां स्थापयति शतलक्षं प्रजप्त्वापि सोर्चा सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्याविधिः स्मृतः 10 वारं पठेदयस्तु सद्यः पापः प्रमुच्यते महादुर्गानि तरति महादेव्याः प्रसादतः सायं ध्यानो दिवसकृतं पापं नाशयति प्रातर्ध्यानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशिथे तुरीयसन्ध्यायां जपत्वां वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जपत्वां देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जपत्वां प्राणानां प्रतिष्ठा भवति भौमाश्विन्यां महादेवी सन्निधौ जपत्वां महामृत्युं तरति स महामृत्युं तरति य एवं वेद इत्युपनिषत्। ॐ तत्सत्।